गं वदे नमः। सिद्धकुञ्जिकाय दूतं शिवाय त्रिणो देवे प्रवक्ष्यामि कुञ्जिकाय दोषमूसमयेन मन्त्रप्रभावेन चण्डिजापशुभो भवेत्। न कवचं नार्गलास्रोतं कीलकं न रसकं न सोक्तिनापि ध्यानं जनन्यासो न च वाचनं कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत् अतिगुह्यतरं देवि देवीनामपि दुर्लभं गोपनीयं प्रति नेन स्वयोनिभिः पार्वती मारणं मोहनं वशं रसं विनोजाटनादिकं पाठमासेन संसिदयेत् कुञ्जिका स्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ग्लौं ॐ क्लीं जूं सः ज्वाल्य ज्वाल्य ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल। हं सं लं झं फट् स्वाहा इति मन्त्रः। नमस्ते रुद्रूपिण्ये नमस्ते मधुमर्दिनि नमः कैटभहारिण्ये नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनि जागृतं हि महादेवी जपं सिद्धं कुरु मे। ऐंकारी सृष्टिरूपा ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च जयकारी वरदायिनी बीजे च वेदानीत्य नमस्ते मन्त्रोपिणी। दां दें दों दुर्जटे पत्नी वां वीं ऊं वागीश्वरी क्रां क्रीं क्रूं कालिका देवी शां श्रीं शूं मे शुभं कुरु। ॐ हुं हुङ्कारूपिण्ये जं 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 जम्बनादिनी ब्रां ब्रीं ब्रूं भैरवी भद्रे भवान्ये ते नमो नमः। ं गं जं टं दं बं यं सं वीं धूं ऐं वीं हं झं द्विजाग्रं द्विजाग्रं त्रोट्य त्रोट्य दीप्तिं गुरु गुरु स्वाहा। प्रां ह्रीं भूं पार्वती पूर्णघां घीं घूं खेश्री तथा सां ह्रीं ह्रूं सप्तति देव्या मन्त्रसिद्धिं कुरु मे। इदं तु कुञ्जिका स्तोत्रं मन्त्रजागृतिहेतवे अभक्ते नैव दातव्यं गोविदं रक्ष पार्वती। यस्सु कुञ्जिका देवी न सप्ततिं पठेत् न तस्य जायते सिद्धिरन्ये रोदन यथा। इति रुद्रयामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिका स्तोत्रं सम्पूर्णम्। ॐ तत्सत्।